ନବରାତ୍ରିର ଦ୍ୱିତୀୟ ଦିନକୁ ମୁଁ ଆପଣଙ୍କୁ ସ୍ୱାଗତ ଓ ଅଭିନନ୍ଦନ ଜଣାଉଛି। ନବରାତ୍ରିର ଦ୍ୱିତୀୟ ଦିନରେ ଆମେ ମା ବ୍ରହ୍ମଚାରିଣୀଙ୍କ ପୂଜା କରିଥାଉ, ଯାହାକି ଆମେ ପୂଜା କରିସାରିଲୁଣି। ମାଙ୍କ ଯାହା ବି ଟିକେ ଆଜି ଭିଡ଼ିଓ କରିଥିଲି, ତାହାକୁ ମୁଁ ଆପଣଙ୍କୁ ଅପଲୋଡ଼ କରିକି ଦେଖିବାକୁ ଚାହୁଁଛି। आभ्यन्तरं ज्योतिदीपयं दीपयं प्रतिगृह्यतात्। ॐ ह्रीं विमलादिव्याय नमः। दीपयं स्वाहा। दीपान्ते आचमनीयं स्वाहा। ରଖିଦିଅ। बोलो। जय माता जी। जोश से बोलो। जय माता जी। ॐ इन्द्राय नमः, नमो जमानं इन्द्रोपातु विष्णुवे अग्नि अग्निदेवता चतुर्थपुरुषा पातु निर्गुण वासु वायु वायु शनि सुभूषितामं पातु मधु अनुतेजं भोजं भुवं पूजन प्रजन व्यस्त सुस्तम धवां कृत्य मातुना पुरुष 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 महादेव प्राय ब्रह्मादि आत्मी रूपं परम नमः। नमस्कारं नमो नमः। ॐ गणपत्यादिदेवताय नमः। आह्वयामि, स्थापयामि। ॐ ब्रह्मणे नमः। ॐ सकलाखण्डं भुक्तं भोजनं। ॐ धर्माय नमः, ज्ञानाय नमः, वैराग्याय नमः, सत्याय नमः, ब्रह्मणे नमः। ॐ महालक्ष्मी नमः। ॐ सकलाखण्डं संयुक्तं दधिघृतलेपं भुक्तं भोजं। তুলে ধরো। ভুক্तं ভোজম। ॐ श्री विमलादित्याय नमः। ॐ सकलाखण्डं संयुक्तं दधिघृतलेपं भुक्तं भोजम। ॐ ह्रीं शैलपुत्रे नमः। अमृतो नैवेद्यं समर्पयामि। ॐ सकलाखण्डं संयुक्तं दधिघृतलेपं भुक्तं भोजम। ॐ ह्रीं ब्रह्मचारिणे नमः। अमृतो नैवेद्य समर्पयामि। नैवेद्यान्त्यात्मनाय स्वाहा। ॐ प्राणाय सोमपानाय संज्ञानाय संज्ञानाय समानाय स्वाहा। ॐ देवीं सर्वभूतेषु शक्तिरूपेण संस्थिता। नमस्तस्यै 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 नमो नमः। समर्पयामि पुष्पमाल्याभिः आचमनीयं जलं दद्याः। ହଁ, ଥାଳି ରେଡି କଲେ ରେଡି ନେଇ। ରେଡି ହେଲା? ହଁ, ହେଲା। ଘିଅ ଦିଆଯାଇଛି କି? ଦୀପ ଅଛି ଗୋଟେ, ଦୀପରେ ମଣି ତାଙ୍କୁ ସେମିତି ଦେଲେ ସିଏ ରହିବ କି ଲମ୍ବା ଚଉଡ଼ା? କିଏ ନନା? ହଁ। ଦୀପରେ ଆଗ ରଖିବା। ଗୋଟେ ଗୋଟେ ପକଡ଼ିବ ନା, ଗୋଟେ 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 ଗୋଟେ। ॐ अग्निदेवतां भावयामि, स्थापयामि, पूजयामि। अग्निदेवताय आवाहनं संस्थापनं सन्निधानं सुरोधं सर्वं धेनुं सामृतं महामुद्राय परिपूर्णानि। ॐ अग्निदेवताय एषो गन्धो नमः। ॐ अग्निदेवताय नमः। एतत् पुष्पाणि गोसटः पुट। ॐ जह ब्रह्मं वेदान्त वेद्यं पुरुषं तथान्य येषों गणाधिपतये नमः। ॐ ह्रीं शैलपुत्रे नमः। एषं नरात्रिकं नमः। ॐ ह्रीं ब्रह्मचारिणे नमः। एषं ब्रह्मरात्रिकं समर्पयाय एषं रात्रिकं समर्पयामि। ॐ जय अम्बे गौरी मैया, जय अम्बे गौरी। ॐ महाव्याहुति होमे विनियोग। ॐ भू स्वाहा इदं भू, ॐ भुव स्वाहा इदं भुवः, ॐ स्वः स्वाहा इदं स्वः, ॐ भूर्भुवस्व अग्नये स्वाहा इदं।